इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेशचन्द्र शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी टोक्यो नगरे जापानस्य पूर्व प्रधानमन्त्रिणः शिंजो आबे इत्येतस्य अन्तिम संस्कारे भागग्रहणानन्तरं नवदिल्लीं सम्प्राप्तः। केन्द्रीयः कृषि कृषक कल्याण मन्त्री नरेन्द्र सिंह तोमरः G20 शिखर सम्मेलने भागग्रहणाय इण्डोनेशियायाः त्रिदिवसीय यात्रावधौ बाली इत्यत्र सम्प्राप्तः। भारतेन 1600-2000 वर्षे अद्यतने एव दिवसे पाकिस्तानम् अधिगृहित कश्मीर क्षेत्रे स्थितान् आतंकपरक शिविरान् विरुध्य शल्यक्रियात्मकं प्रहारं कृतवान् आसीत्। अपि च क्रीडा वार्तासु भारत दक्षिण अफ्रीकयोः मध्ये अनुवर्तमानायाः त्रिस्पर्धात्मिकायाः 20-20 क्रिकेट स्पर्धा मालिकायाः प्रथमा स्पर्धा अद्य तिरुवनन्तपुरम् इत्यत्र समायोजयिष्यते। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदूरतां परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी टोक्यो नगरे जापानस्य पूर्व प्रधानमन्त्रिणः शिंजो आबे इत्येतस्य अन्तिम संस्कारे भागग्रहणानन्तरं नवदिल्लीं सम्प्राप्तः। श्रीमोदी टोक्यो नगरे निप्पोन बुडोकन इत्यत्र स्वर्गीय प्रधानमन्त्रिणे शिंजो आबे इत्येतस्मै श्रद्धाञ्जलिं समर्पितवान्। तदनन्तरं शिंजो आबे इत्येतस्य पत्न्या श्रीमत्या अकी आबे इत्यनया सह मेलनमपि कृतवान्। स्वीय यात्रावधौ प्रधानमन्त्री श्रीनरेन्द्र मोदी स्वीय समकक्षेण जापानस्य प्रधानमन्त्रिणा फुमियो किशिदा इत्यमुना सह द्विपक्षीयां मन्त्रणां कृतवान्। प्रधानमन्त्री श्रीमोदी भारत जापानयोः सहभागित्वं सुदृढीकरणाय अथ स्वतन्त्र समावेशी भारत प्रशान्त क्षेत्रस्य अवधारणायै च स्वर्गीय शिंजो आबे इत्येतस्य योगदानं प्रतिपादितवान् स्मृतवान् च। एतस्मिन् उपवेशने उभयोः नेत्रोः मध्ये क्षेत्रीय वैश्विक प्रकरणेषु अपि चर्चा सञ्जाता। एतदतिरिच्य प्रधानमन्त्री श्रीनरेन्द्र मोदी ऑस्ट्रेलिया देशीयेन प्रधानमन्त्रिणा एन्थनी अल्बनीज इत्यमुना सह अपि संवादं विहितवान्। केन्द्रीयः कृषि कृषक कल्याण मन्त्री नरेन्द्र सिंह तोमरः G20 कृषक शिखर सम्मेलने भागग्रहणाय इण्डोनेशियायाः त्रिदिवसीय यात्रावधौ बाली इत्यत्र सम्प्राप्तः। श्रीतोमरः कनाडादेशस्य कृषि मन्त्रिणा अथ ऑस्ट्रेलियायाः व्यापार विनिर्माण सहायक मन्त्रिणा टिम आयरेस इत्येताभ्यां पृथक् पृथक् द्विपक्षीयां मन्त्रणां विहितवान्। श्रीतोमरेण स्वीय द्विपक्षीय संवादक्रमे उभौ नेतारौ अग्रिमवर्षे भारते समायोक्ष्यमाणे G20 कृषक शिखर सम्मेलने भागग्रहणाय आमन्त्रितौ। भारतेन 1600-2000 वर्षे अद्यतने एव दिवसे पाकिस्तानेन अधिगृहित कश्मीर क्षेत्रे स्थितान् आतंकपरक शिविरान् विरुध्य शल्यक्रियात्मपरकं प्रहारं कृतवान् आसीत्। अवधेयं यत् एतत् आक्रमणं उरी आक्रमणे 18 भटाः वीरगतिं प्राप्तवन्तः। तदनन्तरं 11 दिवसपरं भारतीय सैन्यबलेन 28-31 दिनांकयोः रात्रिकाले एतत् आक्रमण कृतवान्, यत्र आतंकिभ्यः बहुला हानिः जाता। एतेन आक्रमणेन सह भारतेन सन्देशः एषः प्रदत्तः यत् आतंकं विरुध्य आवश्यकतानुसारं भारतं सीमपरं आतंकनाशे समर्थं वर्तते। अन्ते च क्रीडावार्तासु भारत दक्षिण अफ्रीकयोः मध्ये अनुवर्तमानायाः त्रिस्पर्धात्मिकायाः 20-20 क्रिकेट स्पर्धा मालिकायाः प्रथमा स्पर्धा अद्य तिरुवनन्तपुरम् इत्यत्र समायोजयिष्यते। स्पर्धा एषा साय 7 वादने समायोजयिष्यते। इति वार्ताः।